ओ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम् अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्माकं सर्वेषां समाराधकाः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य परमया करुणया विभोर्वात्सल्येन च अद्य पुनरेकवारम् आश्विनमासे शुक्लपक्षे द्वादश्यां गुरुवासरे एतदनुसारम् अक्टोबर् मासस्य 26तमे दिनाङ्के त्रयोविंशति-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं विवेकचूडामणि इति ग्रन्थस्य वयम् उपासनां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः चतुर्भिः उदाहरणैः स्पष्टं कुर्वन्ति कः जीवः किं ब्रह्म। एतैः उदाहरणैः भगवत्पादैः यत् स्पष्टं कृतं तद्विशेषतः अस्माभिः ध्येयमस्ति यत् भगवत्पादैः एव अत्र कश्चिदेकः भेदः दर्शितः जीवब्रह्मणोः। अस्माभिः उच्यते अत्र अभेदवृत्तिः अस्ति, किन्तु अत्र अभेदवृत्तिः नास्ति, कश्चित् भेदः अस्ति, किन्तु सूक्ष्मभेदः अस्ति। एतस्य सूक्ष्मभेदस्य अत्र चतुर्भिः उदाहरणैः चर्चा कृता वर्तते। यदि भगवत्पादाः कथयन्ति एकः खद्योतः अस्ति, एकः सूर्यः अस्ति। खद्योतः नाम जीवः, सूर्यः नाम भुवनभास्करः, येन सम्पूर्णं जगत् प्रकाशितं भवति। तर्हि अत्रैव भेदः स्पष्टः भवति। खद्योतः कश्चित् भिन्नः, सूर्यः कश्चित् भिन्नः, तद्वत् जीवः कश्चित् भिन्नः, ब्रह्म कश्चित् भिन्नम्। एवं प्रकारेण यानि उदाहरणानि प्रदत्तानि सन्ति तैः उदाहरणैः एव ज्ञानं स्पष्टं भवति। किन्तु अत्र व्यष्टि समष्टि भेदरूपेण किञ्चित् सूक्ष्मतया अवलोक्यते चेदेव तत्र अभेदवृत्तिः भवति, नान्यथा भेदः तत्र स्पष्टः वर्तते। कुत्र कूपः अस्ति, कुत्र सागरः अस्ति। एवं प्रकारेण कुत्र राजा अस्ति, कुत्र सेवकः अस्ति, वा कुत्र सेवकः अस्ति, कुत्र राजा अस्ति।
तर्हि एतैः उदाहरणैः एव कदाचित् एतयोर्द्वयोर्मध्ये कश्चित् महान् भेदः इति प्रतीयते। तथापि तत्र अभेददृष्ट्या एव एतयोः तत्त्वयोः अस्माभिः उपासना कर्तव्या इति तात्पर्यं वर्तते भगवत्पादानां। कुत्र परमाणुः अस्ति, कुत्र सुमेरुपर्वतः अस्ति। तर्हि एवं प्रकारेण चतुर्भिः उदाहरणैः यः सिद्धान्तः स्पष्टः कृतः, तस्मिन् सिद्धान्ते पुनः कश्चित् एकः प्रश्नः भवति। यः प्रश्नः इदानीम् अस्माभिः उत्पादितः। एकवारं भगवत्पादाः कथयन्ति यत् जीवब्रह्मणोः कश्चित् भेदः नास्ति। पुनः तत् स्पष्टं कर्तुं 4 उदाहरणानि प्रदत्तानि। तैः उदाहरणैः तु तादृशं प्रतीयते यदेतयोः द्वयोः भेदः अस्ति। नान्यथा तथा वक्तव्यं भवति यत् जीवः प्रातःकालीनः सूर्यः अस्ति यत्र न्यूनः कश्चित् प्रकाशः अस्ति, एवं च ब्रह्म मध्याह्नकालीनः सूर्यः अस्ति यत्र महान् प्रकाशः अस्ति, सम्पूर्णं जगत् येन पूर्णतया प्रकाशितं भवति। तद्वत् ब्रह्मणा एतत् सम्पूर्णं जगत् व्याप्तम् अस्ति, जीवेन सा व्याप्तिः नास्ति, जीवस्य तावान् प्रकाशः नास्ति। एतादृशं किमपि कर्तव्यं वक्तव्यं भवति, किन्तु भगवत्पादैः तथा न प्रोक्तम्। किं तात्पर्यं स्यात् एतस्य? एतस्मिन् विषये अस्माभिः पुनः सूक्ष्मेक्षिकया एतस्य विषयस्य अभ्यासः आवश्यकतया करणीयः भवति। अतः अत्र तयोः द्वयोः भेदः दर्शितः, कश्चित् विरोधः दर्शितः। एकः जीवः अस्ति, एकं ब्रह्म अस्ति। एकः कूपः अस्ति, एकः सागरः अस्ति। एकः खद्योतः अस्ति, एकः सूर्यः अस्ति। तद्वत् अत्र अग्रिमः यः श्लोकः अस्ति तेन कश्चित् एषः भेदः कदाचित् स्पष्टः भवति। महापुरुषाः प्रायः भेदं न कुर्वन्ति, कुत्रापि भेदं न कुर्वन्ति। जीवब्रह्मणोः भेदः अस्ति वा, हरिहरयोः भेदः अस्ति वा, कयोरपि द्वयोः जनयोः मनुष्ययोः कश्चित् भेदः अस्ति, तत्र भेददृष्टिः न भवति। कारणम् एकं सामान्यं वचनमस्ति शास्त्रस्य, भेदकृत् पापकृत् भवति। कुत्रापि भेदः न कर्तव्यः। पापस्य लघ्वी व्याख्या वर्तते इयम्। पापं नाम किम्? तर्हि यत्र यत्र भेददृष्टिः अस्ति तत्र तत्र पापदृष्टिः अस्ति। अतः भेदः न कर्तव्यः, अभेददृष्टिः अस्ति। एवं च अयं दार्शनिकग्रन्थः अस्ति, प्रकरणग्रन्थः, किन्तु एतस्य प्रकरणग्रन्थस्य विषयः अस्ति दर्शनशास्त्रम्। तर्हि अत्र विवेकचूडामणौ भगवत्पादैः अभेददृष्टिः प्रदत्ता। अभेददृष्टेः एव अपरं नाम अस्ति अद्वैतवादः। यत्र द्वैतभावः नास्ति तत्रैव अद्वैतभावः जीवति, नान्यथा अद्वैत शब्दः स्पष्टः न भवति। भगवत्पादानां सिद्धान्तः अद्वैत सिद्धान्तः अस्ति। एवं च अद्वैत सिद्धान्तः तदानीमेव स्पष्टः भवति यत्र भेदः नास्ति। भवतु अत्र 4 उदाहरणानि प्रदत्तानि सन्ति, किन्तु चतुर्णामपि उदाहरणानाम् अस्माभिः तात्पर्यं स्वीकर्तव्यं वर्तते। इति कृत्वा सूचितार्थः, लक्ष्यार्थः, तात्पर्यार्थः अस्माभिः स्वीकर्तव्यः वर्तते। न तु शब्दैः शब्दार्थः स्वीकर्तव्यः, अभिधार्थः अत्र ग्राह्यः। अभिधार्थः न ग्राह्यः, अपि तु लक्ष्यार्थः ग्राह्यः, तात्पर्यार्थः ग्राह्यः, सूचितार्थः ग्राह्यः। तात्पर्यम् एकं भवति, किन्तु तद् रहस्यम् अस्माभिः ज्ञेयमस्ति। उपरिष्टात् यदि अवलोक्यते चेत् सर्वत्र भेददृष्टिः अस्ति, किन्तु तत्त्वम् अवलोक्यते चेत् सर्वत्र समाना दृष्टिः एव वर्तते, समानभावः एव अस्ति। अग्रे पुनः उक्तमस्ति तयोर्विरोधो यमुपाधिकल्पितो न वास्तवः कश्चिदुपाधिरेषः ईशस्य माया महदादिकारणं जीवस्य कार्यं शृणु पञ्चकोशम्। एवं प्रकारेण श्लोकः अस्ति। एतस्य श्लोकस्य आदौ पदच्छेदः तयोः विरोधः अयम् उपाधिकल्पितः न वास्तवः कश्चिद् उपाधिः एषः ईशस्य
माया महदादि कारणं जीवस्य कार्यं शृणु पंचकोशम् इति पदच्छेदः। तर्हि तयोर्विरोधः अत्र अस्माभिः यानि चत्वारि उदाहरणानि दृष्टानि सन्ति, भगवत्पादैः यानि दत्तानि प्रदर्शितानि सन्ति, तयोर्द्वयोर्मध्ये यः विरोधः अस्ति, यः भेदः अस्ति, सः अध्यासजनितभेदः अस्ति। अध्यासजनितभेदः। अध्यास शब्दस्य अर्थः अस्माभिः पूर्वम् अयं शब्दः श्रुतः, ज्ञातः। अध्यास शब्दस्य कः अर्थः भवति? भवत्सु यदि कश्चित् स्मरति चेत् एतस्य पुनः एकवारं स्मरणं कर्तव्यं भवति। अध्यास शब्दस्य अर्थः भवति मिथ्याज्ञानम्। अध्यासः अर्थात् मिथ्याज्ञानम्। भगवत्पादैः तत्र आचार्यचरणैः श्रीमद्वल्लभाचार्यैः जगद्गुरुभिः उक्तं वर्तते यत् देहाध्यासः, इन्द्रियाध्यासः, प्राणाध्यासः, अन्तःकरणाध्यासः, स्वरूपविस्मृतिः इति तत्र उक्तमासीत्। यदा अस्माभिः अध्यास शब्दस्य चर्चा कृता आसीत्, कदाचित् 25+1 श्लोकः अस्माभिः यदा दृष्टः तस्मिन् समये एतस्य विषयस्य चर्चा कृता वर्तते। किन्तु अध्यास शब्दस्य अर्थः भवति मिथ्याज्ञानम्, भ्रान्तिपूर्णं ज्ञानं, भेदयुक्तं ज्ञानम्, अपूर्णं ज्ञानम्, एतादृश कश्चित् अर्थः भवति। अतः तयोः विरोधः अर्थात् तयोः द्वयोः भेदः यः कल्पितः सः भेदः न वास्तवः। वास्तविकः अयं भेदः नास्ति। भवतु खद्योते अपि प्रकाशः अस्ति, सूर्ये अपि प्रकाशः अस्ति, किन्तु एकं तत्त्वं तु समानं निर्गतं। यत् खद्योतस्य तुलना सूर्येण सह न कर्तव्या, तथापि कुर्वन्ति। कारणं किं? प्रकाशः। भवतु अधिकः प्रकाशः नास्ति, खद्योतस्य प्रकाशः अधिकः नास्ति, सूर्यस्य प्रकाशः अधिकः अस्ति, किन्तु सामान्यं तत्त्वं यदेकं तत्त्वम् अत्रापि वर्तते, यदेकं तत्त्वं तत्रापि अस्ति, तर्हि खद्योते अपि प्रकाशः अस्ति, सूर्ये अपि प्रकाशः अस्ति इति प्रकाशः इति एकः सामान्यधर्मः, सामान्यगुणधर्मः अस्ति इति कृत्वा तयोर्द्वयोः तुलना भवति। अतः प्रकाशस्य यत् प्रकाशत्वम् अस्ति तेन कारणेन तत्र अभेददृष्टिः सिद्धा भवति। अतः अत्र विरोधः न कर्तव्यः, अतः अत्र भेदः न कर्तव्यः इति भगवत्पादैः अग्रिमे श्लोके स्पष्टता कृता। कारणं मनुष्यस्य स्वभावः। भगवत्पादैः 4 उदाहरणानि प्रदत्तानि। तानि उदाहरणानि ज्ञात्वा पुनः कश्चित् जीवः, कश्चित् दार्शनिकः, कश्चित् अभ्यासु, कश्चित् तर्कपरायणः जनः वक्ष्यति, कथयिष्यति। किम्? अत्र खद्योतः नाम जीवः, सूर्यः नाम ब्रह्म, तद्वत् सेवकः नाम जीवः, राजा नाम ब्रह्म, तद्वत् एव परमाणुः नाम जीवः, सुमेरुः नाम ब्रह्म, एवं च कूपः नाम जीवः, सागरः नाम ब्रह्म। 4 उदाहरणानि प्रदत्तानि। एतानि 4 उदाहरणानि अस्माभिः न विस्मर्तव्यानि। किन्तु कश्चित् तार्किकः अस्ति, दर्शनपरम्परायाम् एकं सोपानमस्ति तर्कः, किन्तु तत्र स्थितिः दीर्घकालीना नास्ति। तर्कस्य समाधानं भवति चेत् पुनः अग्रे यात्रा कर्तव्या भवति। बुद्ध्याः ये गुणाः निर्दिष्टाः सन्ति तेषु गुणेषु एकः शब्दः अस्ति ऊह। शुश्रूषा श्रवणं चैव ग्रहणं धारणं तथा ऊहापोहार्थ विज्ञानं तत्त्वज्ञानं च धीगुणाः। या दार्शनिकी बुद्धिः अस्ति तस्याः दार्शनिक बुद्ध्याः एते गुणाः सन्ति। तेषु गुणेषु एकः गुणः अस्ति ऊहः। ऊहः शब्दस्य अर्थः भवति तर्कः। पुनः तस्य तर्कस्य समाधानम् ऊह अपोहः। ऊहापोहोर्थ विज्ञानं तर्हि अपोहः, तर्हि तर्कस्य निवारणम् इति भवति। ऊहापोहोर्थ विज्ञानम् इत्यस्य कः अर्थः, किं तात्पर्यम्? तर्हि दर्शनशास्त्रं श्रुत्वा दार्शनिकसिद्धान्तान् श्रुत्वा मध्ये मध्ये कदाचित् तर्कः आगच्छति। तर्कः कर्तव्यः, न कर्तव्यः इति न, किन्तु यदि तर्कस्य समाधानं लभ्यते चेत् समाधानं लब्ध्वा पुनः अग्रे यात्रा कर्तव्या भवति। तत्र
तर्कस्य यत् स्थानमस्ति तत्रैव न स्थेयमस्ति। ऊह अपोह अर्थविज्ञानं तत्त्वज्ञानं च धीगुणाः इति उक्तं वर्तते। तर्हि पुनः अत्र अग्रिमे श्लोके भगवत्पादैः समाधानं प्रदत्तं यद् मया यानि चत्वारि उदाहरणानि प्रदत्तानि सन्ति तेषु उदाहरणेषु मया जीवब्रह्मणोः भेदः कृतः इति न, किन्तु तत्र यत् तात्पर्यमस्ति तत् तात्पर्यं ज्ञेयं वर्तते। यः मनुष्यः तर्के एव तिष्ठति तस्य कः अर्थः? तर्हि अत्र भगवत्पादैः उक्तं महापुरुषाणां दृष्ट्या ये तत्त्वदर्शिनः सन्ति तेषां दृष्ट्या यः मनुष्यः सदा सर्वदा तर्के एव तिष्ठति तर्हि एतस्य अर्थः भवति सा ईश्वरस्य एका माया अस्ति। यदि जीवदृष्ट्या विचार्यते चेत् ते एव पञ्चकोशाः सन्ति। अन्नमयकोशः, प्राणमयकोशः, मनोमयकोशः, विज्ञानमयकोशः, आनन्दमयकोशः। अतः जीवदृष्ट्या विचार्यते यत्र यत्र तर्कः भवति, यत्र यत्र भेददृष्टिः अस्ति, तत्र तत्र यदि जीवदृष्ट्या विचार्यते चेत् तत्र पञ्चकोशाः तत्र कारणभूताः सन्ति। एवं च यदि ईश्वरदृष्ट्या विचार्यते यदत्र तर्कः अनेन कृतः पुनश्च तर्कं कृत्वा अयं तत्रैव स्थितः अग्रे पुनः न गच्छति, समाधानं दत्तं किन्तु तत् समाधानं तेन न स्वीकृतं। समाधान स्वीकरणे अपि तर्कः, नान्यथा समाधानं यदि स्वीक्रियते यथा एकं सामान्यम् उदाहरणम्, अत्र यानि चत्वारि उदाहरणानि प्रदत्तानि सन्ति तानि उदाहरणानि लक्ष्यीकृत्य एव अस्माभिः एतत् समाधानं कर्तव्यमस्ति। अस्माभिः नाम भगवत्पादैः यत् समाधानं कृतं, कारणम् अग्रिमेव श्लोके अनेन महानुभावेन उक्तं वर्तते तयोर्विरोधः अयम् उपाधिकल्पितः। अत्र उपाधिकल्पितः इति कश्चित् एकः भेदः कल्पितः अस्ति, नास्ति। यथा कूपः अर्थात् जीवः, समुद्रः अर्थात् ब्रह्म। तर्हि एतयोर्द्वयोर्मध्ये भेदः कृतः, किन्तु एतस्मिन् भेदेपि यदि अभेददृष्टिः अस्ति चेत् किम् अस्ति? कूपे अपि जलमस्ति, सागरे अपि जलमस्ति। तर्हि जलदृष्ट्या तु अत्र एतयोः द्वयोः साम्यं वर्तते। भवतु कूपस्य भागः लघु अस्ति एवं च सागरस्य भागः विशालः अस्ति। विस्तृतीकरणं यदि अस्माभिः अवलोक्यते चेत् स्थानदृष्ट्या कदाचित् भेदः अस्ति। तर्हि जीवस्यापि ज्ञानं सीमितम् अस्ति, ब्रह्मणः ज्ञानम् असीमितम् अस्ति इति कृत्वा, किन्तु ज्ञानं तु अस्ति, सीमितं वा असीमितं, किन्तु विषयः कः? ज्ञानं। तद्वत् कूपः अस्ति एवं च समुद्रः अस्ति, किन्तु तत्र ज्ञानरूपं तत्त्वं किम् अस्ति चेत् अत्रापि जलमस्ति तत्रापि जलमस्ति। परमाणुः अस्ति वा सुमेरुः अस्ति? तर्हि एकं लघुरूपम् अस्ति, एकं विस्तृतं रूपम् अस्ति, किन्तु रूपं तु अस्ति। तद्वत् एकः खद्योतः अस्ति, एकः सूर्यः अस्ति, किन्तु तत्र समानधर्मः कः अस्ति? प्रकाशः इति समानधर्मः अस्ति। एकः सेवकः अस्ति, एकः राजा अस्ति, तर्हि तत्र समान गुणधर्मः कः अस्ति चेत् अयमपि ज्ञानेन्द्रियैः कर्मेन्द्रियैः पञ्चप्राणैः सम्पन्नः वर्तते। राजा अपि पञ्च ज्ञानेन्द्रियैः पञ्चकर्मेन्द्रियैः पञ्चप्राणैः पञ्चमहाभूतैः एव निर्मितः अस्ति, सम्पन्नः अस्ति। तर्हि तत् साम्यं वर्तते द्वयोः। पददृष्ट्या, धनदृष्ट्या, कार्यदृष्ट्या कदाचित् तत्र भेदः अस्ति, यद् अयं सेवकः अयं स्वामी, अयं कूपः अयं सागरः, अयं खद्योतः अयं सूर्यः, अयं परमाणुः अयं सुमेरुः। चत्वारि उदाहरणानि अस्माभिः कल्पना कर्तव्या। किमर्थम् एतानि एव चत्वारि उदाहरणानि प्रदत्तानि? एतेषां चतुर्णाम् उदाहरणानां बहु गभीरतया चिन्तनस्य आवश्यकता अस्ति। महापुरुषाः यदा उदाहरणं यच्छन्ति चेत् तस्य उदाहरणस्यापि किमपि तात्पर्यं भवति। एवमेव एतानि चत्वारि उदाहरणानि मनसि आगतानि एवं च प्रदत्तानि इति नास्ति, किन्तु अत्र पुनः भगवत्पादैः उक्तं यत् तयोः विरोधः अयम् उपाधिकल्पितः, न वास्तवः अयं भेदः। अयं वास्तविकः भेदः नास्ति। कश्चित् सामान्य जीवः इदमिदानीमेव दर्शनशास्त्रे यस्य प्रवेशः अस्ति सः पुनः विचारयिष्यति। किं विचारयिष्यति? भगवत्पादाः कथयन्ति जीवो ब्रह्मैव न परः चेदत्र पुनः भेदः कृतः। तर्हि अत्र वदतो व्याघातः अस्ति वा?
स्वस्यैव वचनस्य विरोधः अस्ति वा तथा नास्ति। ईशस्य माया महदादि कारणं जीवस्य कार्यं शृणु पंचकोशम् इति अत्र उक्तं वर्तते। तर्हि वास्तविकरूपेण अयं भेदः नास्ति। ईश्वरदृष्ट्या यदि विचार्यते चेत् तत्र मायारूपेण भेदः अवलोक्यते। इदमेव तत्त्वम् अर्थात् माया तत्त्वं यदस्ति तत् पुनः दार्शनिकदृष्ट्या अन्येन तत्त्वेन तद् उपस्थापनीयं भवति चेत् महत् तत्त्वमस्ति। वेदान्तदर्शने अर्थात् अत्र दर्शनपरम्परायाम् ईश्वरः यदा कुत्रचित् भेदं दर्शयति, अस्माभिः विचार्यते यद् इदं जलं सरोवरस्य अस्ति, इदं जलं तडागस्य अस्ति, इदं जलं कूपस्य अस्ति, इदं जलं नद्याः वर्तते, इदं जलं समुद्रस्य अस्ति, इदं जलं वृष्टेः अस्ति, सागरस्य अस्ति, आकाशात् पतितं जलम् अस्ति। किन्तु अन्ततो गत्वा एकस्तु शब्दः समानः वर्तते सर्वत्र। सरोवर इति एकः शब्दः अस्ति, किन्तु सरोवरस्य जलं, कूपस्य जलं, तडागस्य जलं, समुद्रस्य जलं, आकाशात् पतितं वृष्टेः जलं, तर्हि भवतु तत्र भिन्न भिन्न शब्दाः सन्ति, किन्तु एकः शब्दस्तु समानः वर्तते सर्वत्र, जलमिति। तर्हि एतत् जलम् अस्माभिः तत्त्वरूपेण स्वीकर्तव्यमस्ति। यः मनुष्यः कुत्रचित् एकस्मिन् स्थाने चिरं तिष्ठति, अर्थात् सरोवरे एव तिष्ठति चेत् सरोवरस्य भेदः अस्ति तडागेन सह, किन्तु जलस्य भेदः नास्ति। जलदृष्ट्या यदि अवलोक्यते चेत् पुनः एकवारम् अहं भगवन्तं रामचन्द्रं स्मरामि, सभक्तं रामचन्द्रं, सदूतं रामचन्द्रं स्मरामि। किं वदति हनुमान्, पुनः तद्वचनम् अस्माभिः स्वीकर्तव्यम्। देहबुद्ध्या तु दासोऽस्मि, जीवबुद्ध्या त्वदंशकः, आत्मबुद्ध्या त्वमेवाहम् इति मे निश्चिता मतिः। आत्मबुद्ध्या त्वमेवाहमिति मे निश्चिता मतिः इति। तर्हि अत्र आत्मदृष्ट्या विचार्यते चेत् भेदः नास्ति। सरोवरस्य आत्मा कः, तडागस्य आत्मा कः, कूपस्य आत्मा कः, समुद्रस्य आत्मा कः, नद्याः आत्मा कः, तर्हि एतेषां सर्वेषामपि आत्मा जलम्। यदि जलं नास्ति चेत् तत् तत्त्वम् अस्माभिः पूर्णतया न स्वीक्रियते। एकस्मिन् स्थाने जलम् अस्ति, तत् स्थानं कदाचित् सरोवररूपेण प्रसिद्धं वर्तते चेदस्माभिः उच्यते यदिदं सरोवरम्, नारायण सरोवरं भवतु वा, पंपा सरोवरं भवतु वा, मान सरोवरं भवतु वा, बिन्दु सरोवरं भवतु, किन्तु तत्र सर्वेषु सरोवरेषु किमस्ति? जलमस्ति। यदि तत् स्थानं शुष्कं भवति, दीर्घकालं यावत् तत् स्थानं शुष्कं भवति, तत्र जलमेव नास्ति, पश्चात् शनैः शनैः यथा अग्रिमजनाः आगमिष्यन्ति, ये जानन्ति यत् पूर्वमत्र जलमासीत्, एतत् स्थानम् अनेन सरोवरेण नाम्ना प्रसिद्धमासीत्, तस्य मनसि भवति यदत्र पूर्वं जलमासीत्, एवं च एतस्य स्थानस्य गणना अनेन नाम्ना भवति स्म। सः जानाति यद् इदानीं जलं नास्ति, तथापि इदं स्थानं तदस्ति। किन्तु कालक्रमेण किं भविष्यति? ये जनाः न ज्ञास्यन्ति, नूतनाः जनाः कालक्रमेण आगमिष्यन्ति, पुनः तस्मिन् स्थाने जलं न भविष्यति चेत् एतत् सरोवरमासीत् इति ते विस्मरिष्यन्ति। इदमेकं स्थानमस्ति तावदेव वक्ष्यते। कारणम् आत्मारूपं जलं नास्ति इति कृत्वा तस्य स्थानस्य गणना पुनः तेनैव रूपेण न भवति। यावत् कालपर्यन्तम् आत्मा अस्ति तावत् कालपर्यन्तम् एतस्य शरीरस्य मूल्यमस्ति। यावत् कालपर्यन्तं कूपे जलमस्ति तावत् कालपर्यन्तं कूपः अस्ति। पश्चात् किं भवति? शनैः शनैः तत्र अवकरपेटिका भवति। पश्चात् यदि जलं नास्ति कूपे चेत्, तडागः अस्ति किन्तु तडागे जलं नास्ति चेत् पुनः तडागस्य गणना, तडागस्य संज्ञा कालक्रमेण परिवर्तिता भविष्यति। अतः एतत् परिवर्तनं तात्विकदृष्ट्या अवलोक्यते चेत् एतेषु सर्वेषु जलाशयेषु, जलाशयमिति अस्माभिः उच्यते, जलम् एव अस्ति आशयं यस्य स्थानस्य इति जलाशयम्। कूपः भवतु, तडागः भवतु, नदी वा भवतु, समुद्रः भवतु वा सरोवरः भवतु,
तत्र प्राणरूपं तत्त्वमस्ति जलम्। अतः भगवत्पादाः पुनः अग्रिमे श्लोके एतस्य विषयस्य स्पष्टतां कुर्वन्ति यद् अत्र भेदः नास्ति, तयोः भेदः नास्ति। भवतु स्वामी सेवक सम्बन्धः अस्ति, किन्तु तथापि तयोर्द्वयोर्मध्ये भेदः नास्ति, भेदः न कर्तव्यः। कारणं तात्विकदृष्ट्या तत्र समानता अस्ति। आर्थिकदृष्ट्या पददृष्ट्या कदाचित् तत्र भेदः अस्ति। यद् एकः सिंहासने उपविष्टः, द्वितीयः गृहस्य सर्वं राज्यस्य सर्वं कार्यं करोति, स्वच्छतां च करोति इति कृत्वा अयं सेवकः, अयं भृत्यः, अयं राजा, अयं स्वामी। किन्तु तात्विकदृष्ट्या अवलोक्यते चेत् यथा सर्वेषु जलाशयेषु जलं समानं, तद्वत् सर्वेषु जीवेषु आत्मा समानः इति। अत्र पुनः ईशस्य माया महदादिकारणम्, ईश्वरस्य या माया अस्ति तया मायया एव अयं विरोधः, अयं भेदः। यावत् कालपर्यन्तं मायायाः आवरणम् अस्ति, माया शब्दः एव अत्र अस्माभिः केनचित् भिन्नेन शब्देन यदि ज्ञेयः अस्ति चेत् तत्र शब्दः अस्ति महत्, महदादिकारणम् इति उक्तम्। महत् इति एकं कारणम् अस्ति। महत् शब्दस्य कः अर्थः भवति दार्शनिकदृष्ट्या? महत् शब्दस्य अर्थः भवति महत्तत्त्वं नाम बुद्धितत्त्वम्। यत्र भेदः तत्र बुद्धिः। कारणं बुद्धिः एव भेदं जनयति। भेदस्य जननी बुद्धिः अस्ति इति एकः सिद्धान्तः अस्माभिः निष्कासनीयः। एतस्मात् वाक्यात् भेदस्य जननी बुद्धिः अस्ति। भेदः पुत्रः, बुद्धिः जननी। यथा भक्त्याः द्वौ पुत्रौ ज्ञानवैराग्यौ, तद्वत् बुद्ध्याः पुत्रः अस्ति भेदः। यत्र यत्र यस्मिन् यस्मिन् विषये मनुष्यः भेदं करोति तत्र तत्र तस्य बुद्धिः कार्यान्विता अस्ति। तदर्थं दार्शनिक परंपरायां शब्दः प्रदत्तः वर्तते महत् कारणम्, महत् तत्त्वम्। श्रीमद्भागवत महापुराणे बहुधा अयं विषयः चर्चितः। यदा सृष्टि विषयः आगच्छति, सृष्टि रचनायाः विषयः आगच्छति, तत्र तत्र महत् शब्दः प्रदत्तः वर्तते। अत्र महत् शब्दस्य अर्थः भवति बुद्धितत्त्वम्। दर्शन परंपरायां यथा अध्यास शब्दस्य अर्थः भवति मिथ्या ज्ञानम्। एते पारिभाषिक शब्दाः सन्ति। कस्य शास्त्रस्य चर्चा भवति तस्य शास्त्रस्य केचन पारिभाषिक शब्दाः भवन्ति। येषां शब्दानां प्रयोगः तस्मिन् शास्त्रे एव भवति। एवञ्च तैः शब्दैः एव ज्ञानं भवति यत् एतादृशाः शब्दाः सन्ति वा, एतादृशी शब्दावली अस्ति चेत् इदमेव शास्त्रं स्यात्। न्यायदर्शनस्य शब्दावली भिन्ना भवति, सांख्यदर्शनस्य शब्दावली भिन्ना भवति, पुराणानां शब्दावली भिन्ना वर्तते, व्याकरणस्य पदावली भिन्ना अस्ति, शब्दावली भिन्ना वर्तते। तर्हि शब्दैः यथा यथा मनुष्यः अभ्यस्तः भवति तथा तथा सः ज्ञातुं शक्नोति यद् एतादृशानां शब्दानां प्रयोगः भवति, अर्थात् एतस्य शास्त्रस्य चर्चा चलति। यथा पूर्वमपि अस्माभिः ज्ञातं वर्तते। एकेन उदाहरणेन एतस्य विषयस्य स्पष्टता इदानीं कर्तव्या भवति। कया रीत्या शब्दावल्या ज्ञातुं शक्यते यद् इदं शास्त्रमस्ति। एकः गुणशब्दः अस्माभिः स्वीकर्तव्यः, गुणशब्दः। तर्हि साहित्यशास्त्रं चलति, एवञ्च यदि तत्र गुणशब्दः आगच्छति चेत् तत्र गुणशब्दस्य कः अर्थः भवति? तर्हि तत्र गुणशब्दस्य अर्थः भवति माधुर्य ओज प्रसाद इति त्रयः गुणाः इति साहित्यदर्शने, साहित्यशास्त्रे गुणशब्दस्य अर्थः। अयमेव गुणशब्दः यदा व्याकरणस्य वर्गे प्रयुक्तः भवति तर्हि तत्र गुणशब्दस्य कः अर्थः भवति? अदेङ्गुणः आद्गुणः इति अर्थः भवति। पुराणस्य वर्गे यदा गुणशब्दः आगच्छति तत्र कः अर्थः भवति? तर्हि तत्र अर्थः भवति सत्त्वगुणः, रजोगुणः, तमोगुणः। न्यायदर्शनं यदा तर्कसङ्ग्रहः आगच्छति चेत् तत्रापि 24 गुणाः, तर्हि तत्र गुणशब्दस्य कश्चित् भिन्नः अर्थः भवति। तर्हि एकः एव गुणशब्दः अस्ति, किन्तु तस्य शास्त्रस्य यः पारिभाषिक शब्दः अस्ति, पारिभाषिक दृष्ट्या यदि अवलोक्यते चेत् तस्य गुणशब्दस्य कश्चित् विलक्षणः भिन्नः अर्थः भवति। अत्र भगवत्पादाः कथयन्ति तयोर्विरोधः न कर्तव्यः, एतयोर्द्वयोर्भेदः न कर्तव्यः। तथापि यदि भेदः भवति चेत् तत्र कारणं किम्? अयं वास्तविकः भेदः नास्ति, उपकल्पितः भेदः वर्तते।
चत्वारि यानि उदाहरणानि प्रदत्तानि सन्ति। जलाशयानाम् अस्माभिः या चर्चा कृता वर्तते, तर्हि जलाशयानां नामानि भिन्नानि भिन्नानि सन्ति, किन्तु तत्र जलं तु समानमेव अस्ति। तद्वत् यानि चत्वारि उदाहरणानि विगतेषु श्लोकेषु अस्माभिः विलोकितानि सन्ति, तेषु उदाहरणेषु अपि भेदः न कर्तव्यः। भेदः दृश्यते चेत् भगवत्पादाः पुनः स्पष्टतां कुर्वन्ति, न वास्तवः, वास्तविकः भेदः नास्ति, कश्चिद् उपाधिरेषः, अयं कश्चिद् उपाधिः अस्ति। उपाधि शब्द पुल्लिङ्गे अस्ति, अतः अयं कश्चिद् उपाधिः एषः, एषः कश्चिद् उपाधिः, उपाधि प्रदत्ता, उपाधिः प्रदत्तः अस्ति, उपाधिः प्रदत्तः अस्ति। अत्र उपाधिः नाम संज्ञा, काचित् संज्ञा प्रदत्ता वर्तते, नामकरणं कृतमस्ति। यद् अयं सेवकः, अयं स्वामी इति नामकरणं कृतम्। उपाधिः कश्चिद् अस्ति, सेवकः इति कश्चिद् उपाधिः, राजा इति कश्चिद् उपाधिः। तद्वत् खद्योतः इति कश्चिद् उपाधिः। व्याकरणदृष्ट्या पुनः एतस्य चर्चा क्रियते चेत् नामपदमस्ति, संज्ञापदमस्ति, नामपदमस्ति। खद्योतः इति एकं नाम, सूर्यः इति एकं नाम, अयम् उपाधिः कश्चित्, न वास्तवः भेदः। पुनः एकवारं तद्वचनं स्मरामि, उपनिषदः, एकोऽहं बहुस्यां प्रजाये, यदा ब्रह्म तत्त्वं विचारयति अहम् एकमेव तत्त्वमस्मि, किन्तु मया विविधानि रूपाणि स्वीकर्तव्यानि सन्ति चेत् सूर्यस्यापि रूपं तद् ब्रह्म एव स्वीकरोति, खद्योतस्यापि रूपं तद् ब्रह्म तत्त्वमेव स्वीकरोति। अतः उपाधिभेदः तत्र अस्ति, नान्यथा तु तात्विकदृष्ट्या समानता एव वर्तते। अतः एकोऽहं बहुस्यां प्रजाये, एकोऽहं बहुस्यां प्रजाये, एकेन विज्ञातेन सर्वं विज्ञातं भवति। एतयोर्द्वयोर्वचनयोः सदा सर्वदा संगति कर्तव्या, सहैव भवति चेत् आत्मा वा अरे द्रष्टव्यः, श्रोतव्यः, मन्तव्यः, निदिध्यासितव्यः इति एकं वचनम्, एवं च आत्मानं विद्धि। एतयोर्द्वयोर्वचनयोः संगतिः कर्तव्या। एकं वचनं तादृशमस्ति, तद्वचनं स्पष्टं कर्तुं द्वितीयम् एकं वचनं भवति, द्वाभ्यां वचनाभ्यां विषयस्पष्टता भवति। अतः तयोः द्वयोः वचनयोः सदा सर्वदा अस्माभिः काचित् संगतिः कर्तव्या। ईशस्य माया महदादिकारणम्। अत्र तृतीये वाक्ये एतस्य श्लोकस्य तृतीयं वचनमस्ति, तृतीयं वाक्यमस्ति, तृतीयं चरणमस्ति, तत्र उक्तं वर्तते यदि ईशदृष्ट्या अत्र काचित् दृष्टिः क्रियते, एवं च यदि भेदः क्रियते चेत् तत्र माया अस्ति, एवं च तत्र महत् इति कारणं वर्तते। किन्तु अयम् एव भेदः यदि जीवदृष्ट्या अवलोक्यते चेत् तत्र कारणमस्ति पञ्चकोशम्। अतः अत्र उक्तं जीवस्य कार्यं शृणु पञ्चकोशम्। अत्र शृणु इति क्रियापदं, सुश्रवणे धातु, लोट् लकार, मध्यम पुरुष, एकवचनं। शृणु, त्वं शृणु, ध्यानपूर्वकं शृणु। ईश्वर दृष्ट्या यदि त्वया अवलोक्यते यदत्र भेदः अस्ति चेत् सा एव माया अस्ति, तदेव महत् कारणम् अस्ति। यदि जीवदृष्ट्या अत्र भेदः अवलोक्यते चेत् तत्र कारणमस्ति पञ्चकोश। भगवत्पादाः पुनः निर्वाणषटके कथयन्ति, न वा पञ्चकोशः, अहं पञ्चकोशेषु अपि विभक्तः नास्मि, तत्रापि समानरूपेण अहम् एकः एव अस्मि। अतः ईश्वरः स्वामी अस्ति, जीवः सेवकः अस्ति, किन्तु एतयोर्द्वयोः कश्चित् विलक्षणः सम्बन्धः अस्ति, विलक्षणः सम्बन्धः। स्थूललोचनाभ्यां तद्द्रष्टुं न शक्यते। यथा अर्जुनः स्थूललोचनाभ्यां द्रष्टुं न शक्नोति, भगवद्दर्शनं कर्तुं न शक्नोति इति कृत्वा स्वयं भगवान् एव कथयति, दिव्यं ददामि ते चक्षुः, अहं दिव्यां दृष्टिं ददामि, तेन तया दृष्ट्या, दिव्यदृष्ट्या तद् ज्ञातुं शक्यते, एवमेव ज्ञातुं न शक्यते। अतः अत्र दार्शनिकसिद्धान्तानामपि अवलोकनं कर्तव्यं। कारणं महापुरुषाणां वाणी अपि एकं विराट् स्वरूपमस्ति। तद् विराट स्वरूपं यदि द्रष्टव्यमस्ति चेत् एका दिव्या दृष्टिः अपेक्षते। तस्याः दिव्यदृष्टेः दानं महापुरुषाः कुर्वन्ति। यथा तत्र भगवान् करोति दिव्यदृष्टिदानं, पश्चात् अर्जुनः पश्यति भगवतः तद्विश्वरूपं, तद्वदत्र महापुरुषाणां यानि वचनानि सन्ति, वाग्विलासः अस्ति,
वचनानां विश्वम् अस्ति तद् विश्वं यदि ज्ञेयम् अस्ति चेत् तदर्थमपि एका दिव्या दृष्टिः अपेक्षिता वर्तते। यदि सा दिव्या दृष्टिः अस्ति चेदेव ज्ञातुं शक्यते। अतः एकं परमं सत्यम् अस्ति, किन्तु तत् परमं सत्यं सर्वेपि न जानन्ति। केषुचित् मायायाः आवरणम् अस्ति इति कृत्वा ते न जानन्ति, कुत्रचित् महत्तत्त्वं कारणम् अस्ति इति कृत्वा ते न जानन्ति, एवं च कुत्रचित् पञ्चकोशानां कश्चित् एकः भेदः अस्ति इति कृत्वा ते न जानन्ति। किन्तु पारमार्थिक दृष्ट्या, दार्शनिक दृष्ट्या महापुरुषाणां कृपा प्रसादेन येन साधकेन दिव्या दृष्टिः प्राप्ता वर्तते सः जानाति। किं जानाति? परमं सत्यं किम् इति सः जानाति। सर्वे न जानन्ति, किन्तु ते एव जानन्ति। यमेवैष वृणुते स तेन लभ्यः। यस्य महा साधकस्य चयनं भगवान् करोति वा कश्चित् महापुरुषः करोति स एव जानाति, अन्ये न जानन्ति इति अत्र कथनस्य तात्पर्यम्। अतः एतस्य श्लोकस्य त्रयः शब्दाः महत्वपूर्णाः सन्ति मम दृष्ट्या। ते त्रयः शब्दाः के सन्ति? एकः शब्दः अस्ति माया, द्वितीयः शब्दः अस्ति महत्तत्त्वं, तृतीयः शब्दः अस्ति पञ्चकोशः। किमर्थं तर्हि अस्ति तत्र कारणभूतं तत्त्वं भेददृष्टिः, किन्तु भेदस्य कारणं किमस्ति? किमर्थं भेदः अवलोक्यते चेत् तत्र कारणमस्ति एतत्त्रयम्। यदि एतेषां त्रयाणां निवारणं भवति चेत् अभेददृष्टिः आगच्छति। यावत् कालपर्यन्तं दृष्टिः नास्ति तावत् कालपर्यन्तं जगत् केन प्रकारेण द्रष्टव्यमस्ति इति बोधः अपि नास्ति। महापुरुषाणां वचनैः इदं सर्वं सिद्धं स्पष्टं च भवति। अतः महापुरुषाः सेवनीयाः। सेवनीयो महावृक्षः फलच्छाया समन्वितः, यदि दैवात् फलं न स्यात् छाया केन निवार्यते। एवं प्रकारेण अयं महापुरुषः अस्माभिः सेव्यते। भगवत्पादाः सेवनीयाः, इदमेव अत्र कथनस्य तात्पर्यं वर्तते। कालः सञ्जातः इति कृत्वा द्वाभ्यां श्लोकाभ्यां धन्यवादपुरस्सरम् अयं जनः अत्रैव विरमति। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ